हरिः ओम् श्रीमन्नारायणीयमुडव दशकमुतार वर्णनमुरवनिताप्त दिव्यमायम् सुरवनिताप्त दिव्यमायम् शक्राय स्वयमुपदाय तत्र भूयः सक्राय स्वयमुपदाय तत्र भूयः नागेन्द्र प्रति मृदिते शशापशक्रम् नागेन्द्र प्रति मृदिते सशापशक्रम् देवतां स जानाम् देवतां स देवतां स देवतां सजानम् स जानन् दुर्वासा सुरवनितात्त शक्राय स्वयमुपदाय तत्र भूयः नागेन्द्रप्रतिमृदिते प्रति

निष्प्रभेषु देवेष्वप्यसुरचितेषु निष्प्रभेषु शर्वाद्याः कमलजमेत्य सर्वदेवा सर्वाद्याः कमलजमेत्य सर्वदेवा निर्वाणप्रभव भवन्तमापुः निर्वाणप्रभव भवन्तमापुः शापेन प्रथित जरेध निर्जरेन्द्रे देवेष्वप्यसुरजितेषु निष्प्रभेषु सर्वाद्याः कमलजमेर्य सर्वदेवा निर्वाणप्रभव समम् भवन्तमापुः ब्रह्माद्यै स्तुतमहिमा चिरम् तदानीम् ब्रह्माद्यै स्तुतमहिमा चिरम् तदानीम् प्रादुष्यन् वरद पुरः परेण धाम्ना प्रादुष्मन् वरद पुरः परेण धाम्नाः हे देवादिति जकुलैर्विधाय सन्धिं हे देवादिति जगुलैर्विधाय सन्धिम् पीयूषम् परिमथतेति पर्यसास्त्वम् पीयूषम् परिभगतेति पर्यसास्त्वम् ब्रह्माद्यैस्तुतमहिमाचिरम् तदानीम् प्रायुषन् वरद पुरः परेण धाम्ना हे देवादिति जकुलैर्विधाय सन्धिम् पीयूषम् परिमथतेति पर्यसा स्वम् सन्धानम् कृतवति दानवैसुरौहे सन्धानम् कृतवति दानवैसुरौहे मन्थानम् नयति मदेन मन्दराद्रिम् मन्थानम् नयति मधेन मन्दरात्रिम् भ्रष्टेस्मिन् बदरमिवोद्वहन् खगेन्द्रे भ्रष्टेस्मिन् बदरमिवोद्वहन् खगेन्द्रे सद्यस्त्वम् विनिहितवान् पयः पयोधौ सद्यस्त्वम् विनिहितवान् पयःपयोधौ सन्धानम् कृतवती दानवैसुरौ सुरौ हे मन्थानम् नयति मदेन मन्दराद्रिम् भ्रष्टेस्मिन् बदरमिवोद्वहन् खगेन्द्रे सल्य विवाय पय आधाय द्रुतमत वासुकिं वरता

मुखे करो सुरारीन। भ्या भ्या मुखे करो करोसुरारीन आधाय तम भुजग मुखे पाथो धौ विनिहित सर्व बीज जा जाले प्रारब्धे मथनविधौ सुरासुरै व्याजातम् भुजगमुखे करो सुरारीनम् क्षुब्धाद्रौ क्षुभितजलोदरे तदानीम् छुप दादरों छुपी ता जलों दरे ता निमग्ने दुग्धाब्धौ गुरुतर भारतो निमग्ने देवेषु व्यथिता तमेशु तत प्रियई देश व्यथितमेशु तत्णईशी कमठतनु कठोर पृष्ठा प्राणी कमठतनु कठोर पृष्ठा शुद्धाद्रौ द्रौ तदानीं जलोद आरतो निमग्ने देवेषु व्यथिततमेषु तत्प्रियैषी प्राणैषी कमठतनुम् कठोरपृष्ठाम् वज्रातिस्थिरकरकर्परेण विष्णो वज्रातिस्थिरकरकर्परेण विष्णो विस्तारात्

म् निर्मग्नौ क्षिति धरनाथमुन्निनेथा वज्राति स्थिरतरकर्परेण विष्णु विस्तारात् परिगतर लक्षयोजनेन अम्भोधेः कुहर वर्ष्मणा निर्मग्न श्रितिधरनाथ मुलेथ उन्मग्ने झटिति तदा धराधरेन्द्र उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेधुदृमी संमदेन सर्वे आविश्यद्वितयगणेऽपि सर्पराजे आविश्यद्वितय गणेऽपि सर्पराजे वैवस्यम् परिसमयन्नवृधस्तान् वैवस्यम् परिसमयन्न विवृधस्तान् उन्मग्ने झटिति तदा धराधरेन्द्रे निर्मेधुदृढमिह सम्मतेन सर्वे आविश्य द्वितय गणेपि सर्पराले वैवस्यम् परिशमयन्न विवृतस्तान् उद्दामभ्रमण जगोन्न मिरीन्द्र म भ्रमण जवोन्नम गिरीन्द्रा न्यस्तैक स्थिरतरहस्त पङ्कजम् त्वाम् यस्तैकस्थिरतरहस्तपङ्कजम् त्वाम् अभ्रान्ते विधिगिरिसाधयः अभ्रान्ते विधिगिरिसाधयः प्रमोद भ्रान्ता प्रमोदादुभ्रान्ता नुनुरुपात्त पुष्पवर्षाः नुनुरुपात्त पुष्पवर्षाः उद्भ्रामभ्रमणजवो न मध्येन्द्रन्यस्तैरसिरनस्तपम् ुद्दाम भ्रमण जवो न मद्मद्गिरीन्द्रम् न्यस्तैक स्थिरतरहस्तपङ्कजम् त्वाम् पुष्पवर्षाः दैत्यौे भुजग मुखाने तप्ते दैत्यौे भुजग मुखा लेन तप्ते तेन ठिदसुले किंचिदाते ते। नशकुले किञ्चिदा ते कारुण्यात् तव किल देव वारिवाः कारुण्यात् तव किल देव वारिवाः प्रावर्षन्न मरगणान्न दैत्यसङ्घान् प्रावर्षन्न मरगणान्न दैत्यसङ्घान् दैत्यौघे भुजदमुखानिलेन तक्ले तेनैव सकुलेऽपि किञ्चिदार्दे कारुण्यात्तव किल देव वारिवाहाः प्रावशन् मरगणान्न दैत्यसङ्घान् उद्भ्राम्यद् बहुते तिमिनक्र चक्रवाले उद्ब्राम्यत् बहु तिमिन चक्रवाले तिमिनक्र चक्रवाले तिमिनक्र चक्रवाले तत्राब्धौ चिरमधितेपि निर्विकारे तत्राब्धौ चिरमधितेऽपि निर्विकारे एकस्त्वम् करयुग पृष्ट सर्पराजः एकस्त्वम् सर्परा करयुग कृष्ण सर्पराजः अधिकृष्ण खलु कृष्ट एकस्त्वम् करयुग एकस्त्वम् करयुगकृष्ट सर्पराजः सम्राजन् पवनपुरे स पाहिरोगात् सम्राजन् पवनपुरे स पाहिरोगात् उद्भ्राम्यद्बहुतिमिनक्रचक्रवाले పవన పురేస పాహిరోగాత్ కూర్మావతార వర్ణనము అనే ఇరవై ఏడవ దశకము సమాప్తము ఇది కూడా తర్వాతి దశకములో కంటిన్యూ అవుతుంది చరిత్ర కాబట్టి ఇక్కడ మనం నారాయణ చెప్పడం లేదు హరి ఓం